नमः हरिः ओम् नेत्राजन्यः नेत्राजन्यहाङ्गे स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविन्दाय नमः विष्णवे नमः मत्स्योदयाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः श्रीकेशाय नमः पद्मनाभाय नमः दामोदराय नमः निर्दिष्टाय नमः वासुदेवाय नमः वैजन्ताय नमः दुर्गाय नमः पुरुषोत्तमाय नमः अदोक्षिताय नमः नारसिंहाय नमः चिताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरे नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः उत्तिष्ठन्तवज्रविशाचाः ये देवं भारताः ये तेषां सर्वतोनः ब्रह्मकर्मसमारभेदम्बोः अम्बुवः ओम स्वाहा ओम महाः ओम जनाः ओम तपः ओम सत्यम् ओम तत्सवितुर्वरेण्यं भगवदेवस्य धीमहि धियो यो नः प्रचोदयात् मापोज्यते न संवृतं ब्रह्मपूर्वोत्सवं श्रीभगवताग्नेय भगवद्गीतां शुभे शोभने द्वितीयमुहूर्ते श्रीमहाविष्णुराग्नेय प्रवर्तमानस्याद्य ब्रह्मणः द्वितीयप्रार्थे श्वेतवराहकल्पे वैवस्वतन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायुदिग्भागे महानद्योर्मध्यदेशे वर्तमानं व्यावहारिकचान्द्रमानस्य श्रीप्रणवसरे शुभपक्षे शुभदितो शुभवासरे शुभनक्षत्र शुभयोग शुभकर्ण एवं गुणविशेषविशिष्टायाम् अस्यां शुभदितो अस्य यजमानस्य गोत्रस्य नाम्यस्यां गौतमदेवतरस्य भोगे भुजङ्गमणिरामाशरणस्य लक्ष्मणसन्मानस्य गोपालचरणं सत्यवतीनं च यामिनीनं च धामिनीनस्य सह कुटुम्बानां गौतमदेवतरस्य कृष्णमाचार्यस्य सूर्यमणिनस्य ऐश्वर्यनस्य हेमन्तनस्य सह कुटुम्बानां ब्रह्मदेवतरस्य अमरदीपनस्य कल्याणिनस्य अक्षितलक्ष्मीनस्य ऋतिकानन्दस्य सह कुटुम्बानां सनातनगोत्रस्य अशोकशालिनस्य लक्ष्मीबायनस्य संतोषकुमारनस्य नवज्योतिनस्य कार्तिकेयनस्य भानुप्रियानस्य स्वातिनस्य सहकुटुम्बानां उपनयनगोत्रस्य अशोकेन्द्रनस्य गोपालनस्य कौशिकनस्य तूरणनस्य सहकुटुम्बानां सुवर्णगोत्रस्य चन्द्रमूर्तिनस्य वैशालीनस्य सहकुटुम्बानां वाडगोत्रस्य वेङ्कटरमणारेड्डस्य श्रीदेवीनस्य साई मनस्विनस्य साई मनोहरनस्य सहकुटुम्बानां शिवसारगोत्रस्य नारायणनस्य अन्नपूर्णानस्य शशाङ्कसायनस्य कृष्णसायनस्य सहकुटुम्बानां पारवगोत्रस्य महेन्द्ररेड्डीनस्य गीता कृष्णरेड्डीनस्य उमानस्य साई प्रीतं रेड्डीनस्य सहकुटुम्बानां तिरुकणालपत्रस्य शरत्चन्द्रस्तुत्यांश भगवान् रेड्डीनस्य शोभानन्दस्य सहकुटुम्बानां गुर्जनोलपत्रस्य हर्षवर्धनरेड्डीनस्य मनीषानन्दस्य नरसिंहरेड्डीनस्य हिन्दुमतिनन्दस्य सहकुटुम्बानां साङ्ख्यासोदरस्य श्रीशरणनन्दस्य विजयलक्ष्मणनन्दस्य श्रीकामनन्दस्य अनुजनन्दस्य वल्लभानन्दस्य श्रीनाथनन्दस्य श्रीवादिनन्दस्य मुखे शेषिनन्दस्य सोनीनन्दस्य विकासनन्दस्य चरुणालपत्रस्य महिमारेड्डीनस्य मञ्जुलानन्दस्य यशवन्तरेड्डीनस्य कवितानन्दस्य सहकुटुम्बानां सौरसेनवर्धनस्य मनोहरनन्दस्य सुजातानन्दस्य कृष्णानन्दस्य बालाजी वेङ्कटनन्दस्य सहकुटुम्बानां दामोदरपत्रस्य वेङ्कटरमणानन्दस्य लक्ष्मीनन्दस्य सहकुटुम्बानां भगवानस्य वंशीकृष्णनन्दस्य हिमदानं सहकुटुम्बानां वैद्युतमहर्षपत्रस्य विजयकुमारनन्दस्य कल्याणनन्दस्य विष्णुवर्धकानन्दस्य श्री इवन सूर्यानन्दस्य सहकुटुम्बानां विकासनन्दस्य विकासनन्दस्य पावनीनन्दस्य लक्ष्मीश्रीनन्दस्य वैभवानन्दस्य सहकुटुम्बानां निगुलपालपत्रस्य मल्लेशनन्दस्य नागवर्णनन्दस्य
परमेश्वरांचे साहित्यानुसार माधवनामस्य सहकुटुंबानं गोपालवर्गस्य आरोग्य संगीतानुसार मोनिकानामस्य नाग जतिन रामनागस्य वेंकटरामस्य श्यामरामस्य सहकुटुंबानं ऐडिपालवर्गस्य बाबूरामस्य शिवकुमारस्य कृष्णकिरणस्य विनय कार्तिकनामस्य दीप्ति माधुरीनामस्य कियानामस्य रोहितानामस्य सहकुटुंबानं पशुपतिनामस्य सत्यनारायणस्य चंद्रकरामस्य नवीन कुमारनामस्य श्रीनितानामस्य सहस्रनामस्य लक्ष्मीनामस्य सहकुटुंबानं यादववर्गस्य मोहन रेड्डीनामस्य वाणीनामस्य ऋषिकेश रेड्डीनामस्य सहकुटुंबानं शिरोनावर्गस्य वेणुगोपाल रेड्डीनामस्य उमादेवीनामस्य हर्षवर्धन रेड्डीनामस्य हरिवर्धन रेड्डीनामस्य सहकुटुंबानं पशुपतिनामस्य शिवप्रसादनामस्य स्वातिनामस्य शौर्यतेजानामस्य सुब्बारावनामस्य वेंकटरमणानामस्य सहकुटुंबानं भारद्वाजवर्गस्य फलितानामस्य यशोनामस्य वेंकटश्रीकान्तनामस्य सहकुटुंबानं कौंडिन्यवर्गस्य नरेंद्रगौडनामस्य अनितानामस्य शशिधरगौडनामस्य सतीशगौडनामस्य सुजातानामस्य आदित्यगौडनामस्य कृतिकानामस्य विनयकुमारगौडनामस्य अवंतिकानामस्य सहकुटुंबानं कौंडिन्यवर्गस्य श्रीधरगौडनामस्य राधिकानामस्य सौम्यानामस्य विजयसाईगौडनामस्य श्राव्यानामस्य सहकुटुंबानं कौंडिन्यवर्गस्य नागभूषणगौडनामस्य स्वरूपनामस्य साहित्यगौडनामस्य संगीतानामस्य सहकुटुंबानं जगदाभरणवर्गस्य वेंकटरमणमूर्तिनामस्य अरुणानामस्य फल्गुनीनामस्य सहकुटुंबानं रामायणवर्गस्य संगीतानामस्य द्राविणामस्य शयनाचार्यं सहकुटुंबानं पशुपतिब्रह्मवर्गस्य नागराजनामस्य श्रीलतानामस्य शिवकुमारनामस्य आकांक्षानामस्य सहकुटुंबानं मिथुनकुलवर्गस्य ईश्वररावनामस्य सत्यवतीनामस्य लोकेशनामस्य नंदितानामस्य गुरुचरणामस्य मीरानामस्य किशोरनामस्य श्रीलतानामस्य निखिलनामस्य निकितानामस्य गांधीनामस्य नीलकुमार निदेशनं सहकुटुंबानं मातृवर्गस्य सूर्यनारायणमूर्तिनामस्य करुणश्रीनामस्य सहकुटुंबानं कौंडिन्यवर्गस्य कनकराजुनामस्य सीतानामस्य ऋत्विकनामस्य साईरक्षितानामस्य सहकुटुंबानं दक्षिणमहावर्गस्य शंकरनामस्य लक्ष्मीदेवीनामस्य मनोहरनामस्य भानुदेवीनामस्य मिहिरानामस्य गौतमनामस्य सहकुटुंबानं मार्कण्डेयवर्गस्य अच्युतनामस्य सुवर्णसंहितानां चरितानां सहकुटुंबानं भारद्वाजवर्गस्य सामस्य दीपनं शैलेन श्रुतिनं श्राव्यनं सत्यवायोनं सहकुटुंबानं वसिष्ठमहादेववर्गस्य सैदिनेशनामस्य ब्राह्मणानामस्य श्रीहानामस्य सहकुटुंबानं मार्कण्डेयवर्गस्य राममोहन रावनामस्य रेणुकानामस्य साईकृष्णानामस्य प्रीतिनां सहकुटुंबानं धनुर्वर्गस्य संतोष कुमारनामस्य रहितानामस्य वेंकटम्मानामस्य सहकुटुंबानं गौरमवर्गस्य पट्टाभि रामाचरणस्य माधवनामस्य सहकुटुंबानं भारद्वाजवर्गस्य रविचन्द्रनामस्य राम अनिलानामस्य सहकुटुंबानं आत्रेयवर्गस्य एम वंशनामस्य लक्ष्मी विजयनामस्य लक्ष्मीरक्षणामस्य सहकुटुंबानं निलुबुरवर्गस्य रवीन्द्र रेड्डीनामस्य सुभाषनामस्य निहारकर रेड्डीनामस्य कार्तिकाय रेड्डीनामस्य रामसुब्बारेड्डीनामस्य नागलक्ष्मीनामस्य सहकुटुंबानं कश्यपवर्गस्य अनुजनामस्य अभिषेकनामस्य सहकुटुंबानं कश्यपवर्गस्य प्रवीणकुमारनामस्य उमानामस्य ऋत्विकनामस्य मानसेन सहकुटुंबानं उत्तमवर्गस्य सरोजिनी भाईनामस्य भाग्यानामस्य श्रीनिवासनामस्य कवितानामस्य सिद्धार्थनामस्य सहस्रनाम सहकुटुंबानं सोमराजवर्गस्य इंदिराबाईनामस्य मोहन शिवकुमारनामस्य श्रुतिनामस्य श्रुतिनामस्य अभिषेकनामस्य सहकुटुंबानं
पुलिगोत्रस्य राजेन्द्रनां च निर्मलां च नितीशं प्रदेशं चारकमं पुरतारवस्य अभिषेकं कनकानान्यस्य नक्षत्रिणान्यस्य रेयाश्रम से धर्ममानं भारतवर्ष सत्यशानं च वाहनान्यस्य समानप्रमाणं पद्मनेडवर्षस्य शिवकुमारस्य शारदानन्यस्य हरेष्टान्यस्य विक्टोरियन् दियानं सिद्धानं शारदाप्रमाणं पाण्डववर्षस्य बालकृष्णान्यस्य मंदिरांचे वेदांचे यशवंत मेरसनचे देवांचे शारदाप्रमाणं सुवर्णवर्षस्य दयानं जातनान्यस्य वरलक्ष्मीनान्यस्य वाणीस्य नन्दनान्यस्य नागराजदेवानां शारदाप्रमाणं पुरमागोत्रस्य रोशनान्यस्य हिन्दूनान्यस्य सदानं विष्णुनं शारदाप्रमाणं अनुगोत्रस्य साईकिरणान्यस्य प्रतिभानस्य षण्मुखानन्दनान्यस्य शारदाप्रमाणं सुपार्थिवगोत्रस्य यतन् बालराजनान्यस्य संज्ञाराणीनान्यस्य ऐश्वर्यानन्दस्य हर्षितानन्दस्य कार्तिकेयराजन धाकुरमन जनदन्यवर्धस्य शंकरानन्दस्य शोभाराणीनस्य शिवकुमारानन्दस्य राधिकानन्दस्य गायत्रीनन्दस्य महेशानन्दस्य श्रियानन्दस्य धाकुरमन कौण्डिन्यवर्धस्य जयरामगौरनन्दस्य राणी जयकुमारानन्दस्य राणी चंद्रपालवर्धस्य हरिप्रसाद रेड्डन ज्योतिनाम जितेंद्र प्रसाद विनीत प्रसाद रेड्डन सायकुटुंबानं परशुराम पुत्रस्य जयकुमारानन्दस्य सदादेवनं शारदानं सद्यानं सायकुटुंबानं कौण्डिन्यवर्धस्य वासवानन्दस्य काव्यानन्दस्य प्रणालीनान्यस्य ज्येष्ठनं सायकुटुंबानं महाराष्ट्रवर्धस्य हनुमन्तस्य लक्ष्मणस्य पादं वाचनस्य भक्तस्य सायकुटुंबानं मुद्रपालवर्धस्य सुधाकरनेन सर्वजनांचा वंशेश्वरला हरियानंदस्य स्वरा देवीनांचा वायुगानांचा धारकुटुंबानं टंगोटवर्गस्य वरुणकुमारेन पुष्पांचा धन्यानंदस्य मदन मोहन रेड्डीनांचा भूलक्ष्मी देवीनांचा धारकुटुंबानं धनजय कौण्डिन्यवर्धस्य धनजय कर्मानंदस्य राजेश्वर लक्ष्मणनंदस्य हर्षवर्धन गौतमस्य धारकुटुंबानं सनातनवर्धस्य सिद्धार्थनन्दस्य प्रियदर्शनस्य शोभा राणीनन्दस्य सहकुटुंबानां मदनवर्धस्य रामगोपालरेड्डीनन्दस्य श्रावणीनन्दस्य गोवर्धनीनन्दस्य विजयदर्शनस्य सहकुटुंबानां मार्कण्डेयवर्धस्य वेणुगोपालनन्दस्य वाणीश्रीनन्दस्य वाणीश्रीनन्दस्य विनीतनन्दस्य प्रत्युषानन्दस्य सहकुटुंबानां कोमनोलवर्धस्य अच्युतरेड्डीनन्दस्य पद्मनन्दस्य राजेश रेड्डीनन्दस्य नम्रतनन्दस्य सहकुटुंबानां यतपालवर्धस्य रविशंकरनन्दस्य वरिष्ठवर्धस्य विश्वनाथ रवीन्द्रनं च निर्मलानन्दस्य अभिजितनन्दस्य सहकुटुंबानां भारतवर्धस्य मधुनारायणनन्दस्य निखिलानन्दस्य सहकुटुंबानां कश्यपवर्धस्य रमादेवीनन्दस्य मनोहरनन्दस्य सूर्यरामस्य सहकुटुंबानां कौण्डिन्यवर्धस्य श्रीहरिहर भास्कर पुल्लशर्मानन्दस्य मीनाक्षीदेवीनन्दस्य श्रीनन्दस्य सहकुटुंबानां तंगोडवर्धस्य संतोष रेड्डीनंच वैशश्रीनंच हंसनी रेड्डीनंच प्रचेत रेड्डीनंच सहकुटुंबानां मुनगोलवर्धस्य वीरत प्रवीण रेड्डीनंच चैतन्यंच अरुषण निर्मलंच सहकुटुंबानां कौण्डिन्यवर्धस्य वसंत विगौनन्दस्य साहित्यजनंच दीपांजनन्दस्य दक्षिणंच सहकुटुंबानां सहकुटुंबानां मुनगोलवर्धस्य वीरत प्रवीण रेड्डीनंच चैतन्यंच अरुषण निर्मलंच सहकुटुंबानां शिववर्धस्य सेंद्रकुमारंच स्टेलानंच सूर्यकुमारंच कार्तिकेयंच सहकुटुंबानां
नागेन्द्रं हर्षोत्रस्य रंजकमदंश मनीषानंदस्य रेणुकानंदस्य धीर्नंदस्य ध्रुवनंदस्य गौतम कुमारनं सहब्रह्मणं गौतमसूत्रस्य फणिकुमारनं सौजन्यनंदस्य वेंकटनिश नागरतेशं सहब्रह्मणं सूर्यप्रभुत्रस्य राजेन्द्रनं सुरेखानंदस्य शिवराम कृष्णप्रसन्नस्य बालाजी प्रसन्नस्य कलावती सहब्रह्मणं धनुर्देवतस्य वीरवेंकट सत्यनारायण वर्मणस्य वाणीनंदस्य सुजनवर्मणस्य लक्ष्मीश्रीनंदस्य अयानं सहब्रह्मणं वसिष्ठवर्गस्य वेंकट सोमनारायणस्य शिल्पनंदस्य दयानंदस्य अर्जुनंदस्य सहकुटुम्बानां मुरावद्गोत्रस्य महेशानंदस्य दयानंदस्य वेंकट सोमनाथ शिल्पनंदस्य दयानंदस्य अर्जुनं सहकुटुम्बानां मुरावद्गोत्रस्य महेशानंदस्य शारदानंदस्य सोमनाथस्य मीनाक्षिनंदस्य सहकुटुम्बानां तिरुमलगोत्रस्य वेंकट कृष्णमूर्तिनंदस्य वीरवाणिनंदस्य दाक्षिणानंदस्य हिमबिन्दुनंदस्य सहकुटुम्बानां श्रीवत्सलभद्रस्य जगन्मोहन रामनंदस्य भावनंदस्य साई मानसनंदस्य भारतेन सहकुटुम्बानां धार्मिकगोत्रस्य श्री कल्याणनंदस्य सुधा राणीनंदस्य श्री वैष्णवन सहकुटुम्बानां वेणुगोत्रस्य अश्विनी रेड्डिनंदस्य पावनीनंदस्य टीना रेड्डिनंदस्य रिया रेड्डिनंदस्य सहकुटुम्बानां गीतागोत्रस्य रमेशं सहकुटुम्बानां ओनागोत्रस्य दुर्गप्रसादनंदस्य सुब्बलक्ष्मणस्य यशवंत वेंकट साईकुमार सहकुटुम्बानां रेणागोत्रस्य अश्विनी रेड्डिनंदस्य पावनीनंदस्य टीना रेड्डिनंदस्य रेया शेड्डिनंदस्य सहकुटुम्बानां वेदगोत्रस्य राकेश सहकुटुम्बानां ओनागोत्रस्य दुर्गाप्रसन्नस्य सुब्बलक्ष्मणस्य यशवंत वेंकट साई कुमारनंस्य श्यामिका गौरीनंदस्य सहकुटुम्बानां स्वानगोत्रस्य अग्निमित्रनंस्य श्रुतिनंदस्य आरुष्टनंस्य ज्ञानेश्वर रत्नानंदस्य सहकुटुम्बानां परिगोत्रस्य अरुणकुमारनंस्य बबीतनंस्य गुणाध्यानंस्य गुणवर्धनंस्य सहकुटुम्बानां परिगोत्रस्य अरुणकुमारनंस्य बबीतनंस्य गुणाध्यानंस्य गुणवर्धनंस्य सहकुटुम्बानां परिगोत्रस्य अनिलकुमारनंस्य सत्यस्वप्नानंस्य सुदीक्षणंस्य सुभाषिकानंस्य चंद्रकारणं सहकुटुम्बानां चिरकुलगोत्रस्य मोहन रेड्डिनंदस्य शशिकानंदस्य श्री लवणेश्वरस्य श्री लक्ष्मणस्य राजा रेड्डिनंस्य सहकुटुम्बानां कमंडलगोत्रस्य रंगैवानंस्य गंगम्मानंस्य सायरामनंस्य जलशरं सहकुटुम्बानां सिंहचंद्रगोत्रस्य वेंकटगुरुचरण कार्तिकनंस्य मधुरिमानंस्य महालक्ष्मी सायद्वितीयनंस्य श्रीनिवास रामानंदस्य सत्यवदन सहकुटुम्बानां काप्रवेणगोत्रस्य राधियानंदस्य अंजम्मानंदस्य कृष्णानंदस्य गंगावानंदस्य श्रीकांतानंदस्य मुरलीनंदस्य जोशानंदस्य सहकुटुम्बानां पचिकामगोत्रस्य रामकृष्णानंदस्य ममतानंदस्य दीपकनंदस्य वैशानंदस्य वेंकटरामनंदस्य लीलानंदस्य सहकुटुम्बानां धनगुरुगोत्रस्य राधामूर्तस्य सुशीलानंदस्य दिनेश कुमारनंदस्य पावनंदस्य सैरानंदस्य सहकुटुम्बानां मुदगुरुगोत्रस्य रंजित कुमारनंदस्य प्रियांकानंदस्य अज्ञानंदस्य आर्यानंदस्य सहकुटुम्बानां नंदिगोत्रस्य रामसोमेश्वर पावनंदस्य विवेकानंदस्य सहकुटुम्बानां विद्यानगोत्रस्य शिवकुमारनंदस्य भवानंदस्य विवेककुमारनंदस्य शुद्धेन सहकुटुम्बानां कोटेश्वर रामनंदस्य देशकुमारनंदस्य वेंकटनिर्धन सहकुटुम्बानां बसवनगोत्रस्य श्रीकांतनंदस्य मोहतानंदस्य श्रेयानंदस्य मुकुंदनंदस्य अनुराधनंदस्य सहकुटुम्बानां शिवगोत्रस्य साईकानंदस्य हेमलतानंदस्य पद्मनंदस्य शैलजनंदस्य सहकुटुम्बानां कोणिगोत्रस्य प्रदीपनंदस्य पद्मनाभनंदस्य बाला महेशनंदस्य वासुदेवनंदस्य सहकुटुम्बानां
यस्य ओम सर्वमंगलमांगल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यंबके देवी नारायणी नमस्ते श्रीमात्रे नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आवाहयामि सिंहासनार्थम् अक्षतानि समर्पयामि श्रीमात्रे नमः पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे शुद्ध आसनं समर्पयामि शुद्धस्नानं शुद्ध आसनं समर्पयामि ओम श्रीमात्रे नमः श्रीमात्रे नमः वस्त्रे युग्मासं पुष्पाणि समर्पयामि श्रीमात्रे नमः ओम श्रीमात्रे नमः यज्ञोपवेदं परमं पवित्रं प्रजापतेज्य शादं भरस्तात् आयुष्मग्रं परमं शुभ्रं यज्ञोपवेदं नमस्ते श्रीमात्रे नमः यज्ञोपवेदार्थम् अक्षतानि समर्पयामि श्रीमात्रे नमः अलङ्करणार्थं पुष्पनर्पणनिवासमस्य श्रेष्ठ दिव्यपुष्पादिवासिता भूता ब्रह्म पवित्रेण भूता सूर्यस्य रश्मिः अलङ्करणार्थं पुष्पाणि समर्पयामि ओम श्रीमात्रे नमः ओम श्रीमात्रे नमः नानाविध परिमलपत्रपुष्प भूजान्ति कुङ्कुमार्चनं करिष्ये ओम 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 प्रकृते नमः विकृते नमः विद्याय नमः श्रद्धाय नमः विभूते नमः श्रव्ये नमः परमात्मिकाय नमः वाचे नमः पद्मार्याय नमः पद्माय नमः सुजये नमः स्वाहाय नमः सदाय नमः सुदाय नमः धन्याय नमः हिरण्मयाय नमः लक्ष्मी नमः नित्यपुष्टाय नमः भावृत्ये नमः आदित्ये नमः नित्ये नमः दीर्घ्याय नमः वसुधाय नमः सुधान्ये नमः कमलाय नमः कांताय नमः कामाक्षे नमः लोकसंभवाय नमः अनुग्रहप्रदाय नमः बुद्धये नमः अनगाय नमः अशोकाय नमः हरिवल्लभाय नमः अमृताय नमः दीप्ताय नमः कृष्णये नमः दारिद्र्यनाशिने नमः ऋतुपुष्करिणे नमः शान्ताय नमः शुक्लमाल्याम्बराय नमः श्रिये नमः भास्करे नमः बिल्वालयाय नमः वरारोहाय नमः यशस्विन्ये नमः वसुन्धराय नमः उदाराम्बाय नमः हरिण्ये नमः हेममालिन्ये नमः नारायणीरत्ये नमः श्रिये नमः श्रेणस्वामिने नमः शुभवेश्वरदानन्दाय नमः वरलक्ष्म्ये नमः असुप्रदाय नमः कन्याप्राकाराय नमः समुद्रतनयाय नमः जयाय नमः मंगलादेव्ये नमः विष्णुवाक्यस्तरसिदाय नमः नारायणसमाश्रिताय नमः दारिद्र्यविध्वन्ये नमः सर्वपत्रवारिण्ये नमः नवदुर्गाय नमः महाकाल्ये नमः ब्रह्मा विष्णुद्वात्मकाय नमः त्रिकालज्ञानसम्पन्नाय नमः भुवनेश्वर्ये नमः ओम केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः सूर्याय नमः विक्रमाय नमः वामनाय नमः वीराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः कृष्णाय नमः वसुन्धराय नमः रांगाय नमः रांगाय नमः हरिण्ये नमः हेममालिन्ये नमः नारायणीरत्ने नमः विद्महे नमः श्रेणस्वाम्याय नमः भवेशमदानन्दाय नमः वरलक्ष्म्ये
महालक्ष्म्यै नमः वसुप्रदाय नमः हिरण्यप्राकाराय नमः समुद्रधन्याय नमः दियाय नमः मंगलादेवी नमः विष्णुवाक्यसरस्वती ऋषिकेश पद्मनाभाय नमः दामोदरं वेङ्कटेशं वासुदेवं दलिताय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अभक्षिताय नमः तारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः भयेन्द्राय नमः हरये नमः श्रीकृष्ण श्रीकृष्णपरब्रह्मणे नमः ॐ हिरण्यवर्णां हरिणीं सुवर्णरसोजां इन्द्रां हिरण्मयीं लक्ष्मीं जातवेदमावः तां मनावः जातवेदो लक्ष्मीमपगामिनीः यस्यां हिरण्यं इन्द्रयङ्गामस्संपुरुषाणाम् अस्मपूर्वान्नदमद्यां मध्यमादप्रबोधनं यं देवीं प्रापये श्रीमदेवीव प्राकारां माद्राङ्गं दत्तां तर्पयन्तीं मध्येसितां पद्मवद्लालितां प्रापये श्रियं श्रीरमेण अयत् लक्ष्मीर्मेण नश्यतु नरशक्का ममागोदं वादसत्यमसीमहि वसुनारूपमन्नस्य महेश्वर्यस्य तामिता कर्दमेन प्रजा भूतां मीशं पदकर्दमं एवं वादय मे कुले मातरं वर्तमारणे आपश्यन्नुज्ञानविज्ञानवशमेगुहे चित्तेकवशमेगुहे अदेवेन मातरं प्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं कर्णां हेममालिनीं सूर्याभिर्मयीं लक्ष्मीं जातवेदमावः आद्रां यक्करिणीं लक्ष्मीं करां वर्तमालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदमावः तां महावः जातवेदो लक्ष्मीमर्वगामिनीं यस्यां हिरण्यं प्रबोधं गावो दास्योऽस्वामः इन्द्रयं पुरुषाणः यशोदिन्द्रियदो भूत्कार्भिर्राज्यमन्नः श्रियः पञ्चदशच्छन्दस्त्रीकामस्वदञ्जते जगेत् आनन्दः कर्तमश्चेति प्रीतेति विश्रुतः अशयत्तेति पुत्रा प्रियन्त्रीदेवी देवता अज्ञाने रत्नमुरोपत्नाक्षी अग्नसम्मदे चुम्मानं हयस्वरत्नाक्षी दिनसमुच्चन्द्रवाण्यं अश्वगायिषवोदायि अनादायि महागणेन्द्रं विंशतां देवी सर्वकामार्थसिद्धे पुत्रपौत्रधनङ्ग्राह्यं मत्स्यस्वाय विवरदं प्रजानां भवति माता आयुष्मन्तं करोतुमां चन्द्रावहं लक्ष्मीभिः सामं सूर्यावहं प्रेमेश्वरे इन्द्रसूर्याग्निसर्वभावं श्रीमहालक्ष्मीं वास्महे धनमध्यधनं वायुधनं सूर्योधनं प्रचोदनम् इन्द्रो बृहस्पतिर्वर्णं नवश्वरे वैनते यशोमन्ते वसवमन्त्रः स्वमन्थनस्य स्वामिनो मश्चिन्तादि स्वामिनि मत्रोदन्तमासनि मलोगोणसु महमदि ॐ जगपञ्जानां भक्तानां देशोकृतं जगेतदा परशं कृतेभिभावद्युवाग्रस्य विद्युतः भवान् कृते सर्वबीजान् यवब्रह्मद्विशोजहि भक्तप्रिये पद्मे पद्महस्ते पद्मालये पद्मधरायुधाक्षी विश्वप्रिये विश्वमनोनुकूले पद्मालपद्मं मयिधनिरत्वं यादावद्नादनस्थ विपुलकटिपति पद्मपत्रायुधाक्षी गम्भीरावर्तना विस्तारवर्णमिता शुभ्रभद्रोत्तरीयां लक्ष्मी दिव्यैर्गजेन्द्रैर्मणिगणगलितैष्णाभिता हेमकुम्भैः हस्तं सा पद्महस्तमोहतु गृहे विदमानस्य गृहे सर्वमाङ्गल्ययुक्तां लक्ष्मीं क्षीरसमुद्रराजनीयां क्रीडङ्करामेश्वर्यं पूर्णमस्योवैदां दीपाङ्करं श्रीमन्मन्दकटाक्षरत्वविवर्धनेन्द्रं गाधरां रामश्रीलोकपुरमेण चरतिजां विजयं कुन्दप्रियां शुद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वरङ्गोपादं विमुद्रं हरे वहन्ति गुणाधनश्चं बालकोटिप्रतिभान्नेत्रं वदेहमुम्बा निर्देशेन्द्रं सर्वमङ्गलमाङ्गल्ये शिवे सर्वाग्रसद्वाहन् घोषणादायुष्मङ्गवर्धन् श्रवन् लक्ष्मी सूर्यवन् श्रीमेशचन्द्र सूर्येन्द्र सर्वमन् श्री महालक्ष्मी वासुदेव नाममित्रं वैद्यं सूर्य रामदो धर्मेन्द्र लक्ष्मीदेव वैनते यशोमन्त बसवमङ्गलरुद्रः सोमन्दास सोमनामश्च सोमे नक्रोदनतमात्रिनरोगोणासु भ्रमति ओं जगपञ्जानावर्तानां वेदोत्तरजगशिला वैशन्तु देवभावरदिवाद्रस्य रज्जुता रोहन्तु ते सर्ववेदान्यमब्रह्मन्त्रियोरे पद्मप्रिये पद्मे पद्महस्ते पद्मालये पद्मरायदाक्षि विश्वप्रिये विष्णुमनोगोले पद्मारवत्नं हिरण्यत्वं यादावत्नादनस्ता विपुलकटितटी पद्मपत्रायदाक्षि गम्भीरावर्तना विस्तनाभरणामिता वस्त्रोत्तरीयां लक्ष्मी दिव्यैर्गजेन्द्रैर्मणिगणघटितैः हेमकुम्भैः नित्यं स पद्महस्ता मोसतु गृहे यजमानस्य गृहे सर्वमाङ्गल्ययुक्ता
लक्ष्मी क्षीरसमुद्रराजनयां श्रीरङ्गदामेश्वरे दासे भूतसमस्तदेवनितां लोकैक दीकाङ्कुरां श्रीमन्मन्दकटाक्ष लब्धविभवद्रह्मेन्द्रं गादर तां त्रैलोक्यकुटुम्बिनीं दर्शितां वन्दे कुन्दप्रियां सिद्धलक्ष्मीर्मुख्यलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना ममदर्वदा वरांसोपातं भीतिमुद्रं करे वन्दे कमलासनस्तां बालाशुकोटिप्रतिभान्विनेत्र मलेहमम्बां देवीसरिन्तां सर्वमङ्गलमाङ्गल्ये दे सर्वादिशरण्येत्रम्बके देवी नारायणमस्ते महादेवी श्रीमहे विष्णुवत्नीतिमहे तन्नो लक्ष्मी प्रचोदयात् श्रीमात्र नमः ॐ जातवेदस्य श्रावणमसोमवति यतो विदहाति वेदः सनः परशुर्दुर्गानिस्वा ज्ञाने वसन्तयतात्यग्निः तामग्निवर्णान्तवदान्तं वैवसनीं कर्मफले दुष्टः दुर्गान् देवीं शरणमहं प्रपद्ये तदरसितसे नमः अग्नेत्वं वरयानव्य अस्मान् स्वस्य वेद दुर्गानि विश्वः कोष्ठपृथिवे बहुलान उर्वे भवा लोकाय अनयायुधन्यो विस्पानिनो दुर्गः जातदेवस्सिन्दन्नाव दुर्गादिवैरे अग्ने अग्निवन्मनदाघ्नानोस्माकं गोत्तरित तनोनाथ कुशलाय जगवन्तरमाणः उग्रमग्निवन्मुदेव परमा सुरष्टादुसहस्रजगदुर्गानि विश्वा क्षामद्देव अनिजवेदात्यग्निः रत्नोशिखमेभ्य अध्वरेषु धनाच्च होत नव्यक्षतच्चे स्वाञ्च आग्ने तनुलं विप्रियस्वास्वक्षिन्दसौभगमाय यस्व वो भेदश्चयोर्यद्गन्धवेन्द्र विष्णु धनुकञ्चर्यमागस्य विष्णुमहितन्मदानो वैष्णवीं लोक नवादयन्तां कात्यायनाय विद्महे कन्याकुमारीमहि तन्नो दुर्गे प्रचोदयात् श्रीनाथनाविद परिमलपत्रपुष्पपूजाय पुष्पमरार्चनं समर्पयामि परिशिंचामि अमृतमस्तु अमृतवस्त्राणमसि ऊर्जस्करकं बलकं चोमाद्यं कर्पूरनीराजनम् नीराजनानन्तरं शुद्ध आत्मनीयं समर्पयामि प्रसंगितायने नमो वयं वै विष्णाय गुणयतनेन्द्र मां कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वैश्रवणाय महाराजाय नमः ओं तद्वायुः ओं तदात्मा ओं तत्सत्यं ओं तत्सर्वं ओं तत्पुरोतमः
अन्तःसरदिभरेश तच्चरदिभूते शुभायां विश्वं मूर्तिशौत्वं यज्ञस्त्वं वषट्कारस्तमिन्द्रस्वगं रुद्रस्वगं विष्णत्वं ब्रह्मत्वं प्रजापतिबन्धुताभोज्य धीरसमृतं ब्रह्मापूर्वस्वं श्रीमाद्यनमः मन्त्रपुष्पनाद्यामि श्रीमाद्यं दर्शनमस्कार साष्टांगमस्कार अपरानमस्कार पूजां समर्पयामि श्रीमाद्यनमः मन्त्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वरे पूजितन्मयादेवी परिपूर्णं तस्मन्यद्यावाहनादि षोडशोपचारपूजां च कुङ्कुमार्चनं समर्पयामि।